ओं गणानान्त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनं प्रणो देवी सरस्वती वाजेभिर्वाजनीवती धीनामवित्रीवतु गुरुब्रह्मा गुरुर्विष्णुर्गुरुदेवो महेश्वरः गुरुसाक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गजाननपद्मार्कं गजाननमहर्निशम्मनेकदं तं भक्तानां एकदन्तमुपास्महे। वागीसाद्यास्य मनसः सर्वार्थानामुपक्रमे यन्नत्वा कृतकृत्याः स्युः तं नमामि गजाननं। शारदा शारदाम्बोजवदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिः सन्निधिं क्रियात्। ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलं। यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। मनोजवं मारुतुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। वैदेही सहितं सुरद्रुमतले हैमे महामण्डपे मध्ये पुष्पकमासने मणिमये वीरासने सुस्थितम् अग्रे वाचयति प्रभञ्जनसुते तत्त्वं मुनिभ्यः परं व्याख्यान्तं वरदादिभिः परिवृतं रामं भजे श्यामलं वामे भूमिसुता पुरश्च हनुमान् पश्चात् सुमित्रासुतः शत्रुघ्नो भरतश्च पार्श्वतलयोः वायव्याधिकोणेषु च सुग्रीवश्च विभीषणश्च युवराट् तारासुतो जाम्बवान् मध्ये नीलसरोजकोमलरुचिं रामं भजे श्यामलं। माता रामो मत्पिता रामभद्रो भ्राता रामो मत्सखा राघवेशः सर्वस्वमे रामचन्द्रो दयालुः नान्यं देवं नैव जाने न जाने। नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रियमानिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। श्रीगुरुभ्यो नमः। हरिः ओम्। ततः शासनमाज्ञाय भ्रातुः सुभतरं प्रियं गत्वा सप्रविशेषासु सुयज्ञस्य निवेशनं तं विप्रमग्नियगारस्थं बन्दित्वा लक्ष्मणोऽब्रवीत् सखेभ्यागच्छ पश्य त्वं वेश्म दुष्करकारिणः। ततः सन्ध्यामुपास्यासु गत्वा सौमित्रिणा सह जुष्टं तत् प्राविशल्लक्ष्म्या रम्यं रामनिवेशनम्। तमागतं वेदविदं प्राञ्जलिः सीतया सह सुयज्ञमभिचक्राम राघवोऽग्निमिवार्चितं जातरूपमयैर्मुखैः अङ्गदैः कुण्डलैः शुभैः सहेमसूत्रैर्मणिभिः केयूरैर्वलयैरपि अन्यैश्च रत्नैर्बहुभिः काकुत्स्थः प्रत्यपूजयत्। सुयज्ञं स तदोवाच रामः सीता प्रचोदितः हारञ्च हेमसूत्रञ्च भार्यायै सौम्यहारया रसनां चाधुना सीता दातुमिच्छति ते सखे अङ्गदानि विचित्राणि केयूराणि शुभानि च प्रयच्छति सखे तुभ्यं भार्यायै गच्छति वनं पर्यङ्कमग्र्यास्तरणं नानारत्नविभूषितं तमपीच्छति वैदेही प्रतिष्ठापयितुं त्वयि नागशत्रुञ्जयो नाम मातुलोऽयं ददौ मम तं ते गजसहस्रेण ददामि द्विजसत्तमा इत्युक्तः स हि रामेण सुयज्ञः प्रतिगृह्य तत् रामलक्ष्मणसीतानां प्रयुयोजासि शिशःशुभाः अध भ्रातरमव्यग्रं प्रियं रामः प्रियं वदः सौमित्रिं तमुवाचेदं ब्रह्मैव त्रिदशेश्वरम् अगस्त्यं कौशिकं चैव तावुभौ ब्राह्मणोत्तमौ अर्चयाहूय सौमित्रे रत्नैः स्वस्य मिवाम्बुभिः तर्पयस्व महाबाहो गोसहस्रैश्च मानद सुवर्णैरजितैश्चैव मणिभिश्च महाधनैः कौसल्याञ्च य आसीद्भिः भक्तः पर्युपतिष्ठति आचार्यः तैत्तिरीयाणाम् अभिरूपश्च वेदवित् तस्य यानञ्च दासीश्च सौमित्रे सम्प्रदापय कौशेयानि च वस्त्राणि यावत् तुष्यति सद्विजः सौतचित्ररथश्चार्यः सचिवः सुचिरोशिषः तोषयेनं महार्हैश्च रत्नैर्वस्त्रैर्धनैस्तथा पशुकाभिश्च सर्वाभिः गवां दश शतेन च ये चेमे कठकालापा बहवो दण्डमानवाः नित्यस्वाध्यायशीलत्वात् नान्यत् कुर्वन्ति किञ्चन अलसा स्वादुकामाश्च महतां चापि सम्मताः तेषामसीति यानानि रत्नपूर्णानि दापय शालिवाहसहस्रं च द्वेषते भद्रकांस्तथा व्यञ्जनार्थं च सौमित्रे गोसहस्रमुपाकुरु
मेखलीनां महासङ्घः कौसल्यां समुपस्थितः तेषां सहस्रं सौमित्रे प्रत्येकं सम्प्रदापय अम्बा यथा च सा नन्देत कौसल्या मम दक्षिणां तथा द्विजातीन् सर्वांस्तान् लक्ष्मणार्चय सर्वसः ततः स पुरुषव्याघ्रः तद्दनं लक्ष्मणः स्वयं यथोक्तं ब्राह्मणेन्द्राणाम् अददाद्धनदो यथा अथाब्रवीद्बाष्पकलान् तिष्ठतश्चोपजीविनः सम्प्रदाय बहुद्रव्यम् एकैकस्योपजीवनम् लक्ष्मणस्य च धर्मे स्म यद्वे स्म गृहं च यदिदं मम अशून्यं कार्यमेकैकं यावदागमनं मम इत्युक्त्वा दुःखितं सर्वं जनं तमुपजीविनम् उवाचेदं धनाध्यक्षं धनमानीयतामिति ततोऽस्य धनमाजह्रुः सर्वमेवोपजीविनः सरासिः सुमहांस्तत्र दर्शनीयो ह्यदृश्यत ततस्य पुरुषव्याघ्रः तद्धनं सह लक्ष्मणः द्विजेभ्यो बालवृद्धेभ्यः कृपणेभ्यो ह्यदापयत् तत्रासीत् पिङ्गलो गार्ग्यः त्रिजटो नाम वै द्विजः उञ्चवृत्तिर्वने नित्यं पालकुद्दालाङ्गली तं वृद्धं तरुणी भार्या बालानादाय दारकान् अब्रवीत् ब्राह्मणं वाक्यं दारिद्र्येण पीडिता अपास्य फालं कुद्दालं कुरुष्व वचनं मम रामं दर्शय धर्मज्ञं यदि किञ्चिदवाप्स्यसि सभार्या वचनं श्रुत्वा शाटीमाच्छाय दुश्चदाम् सप्रातिष्ठत पन्थानं यत्र रामनिवेशनं भृङ्वङ्गिरसमं दीप्त्वा त्रिजटं जनसम्पदि आपञ्चमायाः कक्ष्याया नैनं कश्चिदवारयत् स राजपुत्रमासाद्य त्रिजटो वाक्यमब्रवीत् निर्धनो बहुपुत्रोऽस्मि राजपुत्रमहायशः उञ्चवृत्तिर्वने नित्यं प्रत्यवेक्षस्व मामिति तमुवाच ततो रामः परिहाससमन्वितं गवां सहस्रमप्येकं न तु विश्रानितं मया परीक्षिपसि दण्डेन यावत् तावदवाप्स्यसि ससाटीं त्वरितः कट्यां सम्भ्रातः परिवेष्ट्यताम् आविद्य दण्डं जिक्षेप सर्वप्राणेन वेगितः सतीर्त्वा सरयूपारं दण्डस्तस्य कराच्युतः गोव्रजे बहुसाहस्रे पपातो क्षणसन्निधौ तं परिष्वज्य धर्मात्मा आतस्मात् सरयूतटात् आनयामासता गोपैः त्रिजटस्याश्रमं प्रति उवाच स ततो रामः तं गार्ग्यमभिसान्त्वयन् मन्नुर्न खलु कर्तव्यः परिहासो ह्ययं मम इदं हि तेजस्तव यद्दुरत्ययं तदेव जिज्ञासुतुमिच्छता मया इमं भवानर्धमभिप्रचोदितो वृणीष्व किं चेदपरं व्यवस्यति ब्रवीमि सत्येन न तेऽस्ति यन्त्रणा धनं हि यद्यन्मम विप्रकारणाद् भवत्सु सम्यक् प्रतिपादनेन तत् मयार्जितं प्रीति यशस्करं भवेत् ततः स भार्यः त्रिजटो महामुनिः गवामणीकं प्रतिगृह्य मोदितः यशोबलप्रीतिसुखोप बृंहिणीः यदाशिषः प्रत्यवदन्महात्मनः स चापि रामः प्रतिपूर्णमानसो महद्धनं धर्मबलैरुपार्जितं नियोजयामास सुहृज्जने चिराद यदार्हसम्मानवचः प्रचोदितः द्विजः सुहृद् भृत्य जनोऽधवा तदा दरिद्रभिक्षाचरणश्च यो भवत् न तत्र कश्चन्न बभूव तर्पितो यदार्हसम्माननदान सम्भ्रमैः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे 32 सर्गः एतत्फलं रामचन्द्र पादारविन्दार्पणमस्तु। स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महिं महिषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु। काले वर्षतु पर्जन्यः पृथिवी सस्यशालिनी देशोऽयं क्षोभरहितो ब्राह्मणाः सन्तु निर्भयाः अपुत्राः पुत्रिणः सन्तु पौत्रिणः
अधनाः सदनाः सन्तु जीवन्तु शरदां शतं चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं प्रोक्तं महापातकनाशनं शृण्वन् रामायणं भक्त्या यः पादं पदमेव वा स याति ब्रह्मणस्थानं ब्रह्मणा पूज्यते सदा। रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः। मंगलं कौसलेन्द्राय महनीय गुणाब्धये चक्रवर्तितनूजाय सार्वभौमाय मंगलं वेद वेदांत वेद्याय मेघश्यामलमूर्तये पुंसां मोहनरूपाय पुण्यश्लोकाय मंगलं विश्वामित्रान्तरंगाय मिथिलानगरीपतेः भाग्यानां परिपाकाय भव्यरूपाय मंगलं पितृभक्ताय सततं भ्रातृभिः सह सीतया नन्दिताखिललोकाय रामभद्राय मंगलं त्यक्तसाकेतवासाय चित्रकूटविहारिणे सेव्याय सर्वयमिनां धीरोदाराय मंगलम्।